ॐ अथ श्री अंगारक स्तोत्रम्। अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृतरोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्तवस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमाम् वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दह्निभौमस्य मङ्गलं बहुपुष्पकैः सर्वं नश्यति पीडा च तस्य ग्रहकृता ध्रुवम्। ॐ अथ श्री अंगारक स्तोत्रम्। अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृतरोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्तवस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमाम् वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दह्निभौमस्य मङ्गलं बहुपुष्पकैः सर्वं नश्यति पीडा च तस्य ग्रहकृता ध्रुवम्। ॐ अथ श्री अंगारक स्तोत्रम्। अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृतरोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्तवस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमाम् वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दह्निभौमस्य मङ्गलं बहुपुष्पकैः सर्वं नश्यति पीडा च तस्य ग्रहकृता ध्रुवम्। ॐ अथ श्री अंगारक स्तोत्रम्।
अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृतरोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्तवस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमाम् वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दह्निभौमस्य मङ्गलं बहुपुष्पकैः सर्वं नश्यति पीडा च तस्य ग्रहकृता ध्रुवम्। ॐ अथ श्री अंगारक स्तोत्रम्। अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृतरोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्तवस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमाम् वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दह्निभौमस्य मङ्गलं बहुपुष्पकैः सर्वं नश्यति पीडा च तस्य ग्रहकृता ध्रुवम्। ॐ अथ श्री अंगारक स्तोत्रम्। अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृतरोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्तवस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमाम् वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दह्निभौमस्य मङ्गलं बहुपुष्पकैः सर्वं नश्यति पीडा च तस्य ग्रहकृता ध्रुवम्। ॐ अथ श्री अंगारक स्तोत्रम्। अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो
महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृतरोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्तवस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमाम् वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दह्निभौमस्य मङ्गलं बहुपुष्पकैः सर्वं नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् ॐ अथ श्री अंगारकस्तोत्रम् अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृतरोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्तवस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमाम् वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दह्निभौमस्य मङ्गलं बहुपुष्पकैः सर्वं नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् ॐ अथ श्री अंगारकस्तोत्रम् अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृतरोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्तवस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमाम् वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दह्निभौमस्य मङ्गलं बहुपुष्पकैः सर्वं नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् ॐ अथ श्री अंगारकस्तोत्रम् अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृतरोगनाशनः
विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्तवस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमाम् वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दह्निभौमस्य मङ्गलं बहुपुष्पकैः सर्वं नश्यति पीडा च तस्य ग्रहकृता ध्रुवम्। ॐ अथ श्री अंगारकस्तोत्रम्। अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृतरोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्तवस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमाम् वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दह्निभौमस्य मङ्गलं बहुपुष्पकैः सर्वं नश्यति पीडा च तस्य ग्रहकृता ध्रुवम्।